जयति तेऽधिकं जन्मना व्रजः। जयति तेऽधिकं जन्मना व्रजः। श्रयत इन्दिरा शश्वदत्र हि। श्रयत इन्दिरा शश्वदत्र हि। दयितदृश्यतां दिक्षु तावकाः। दयितदृश्यतां दिक्षु तावकाः। त्वयि धृता सवः त्वां विचिन्वते। त्वयि धृता सवः त्वां विचिन्वते। शरदुदाशये साधु जातसत्। शरदुदाशये साधु जातसत्। सरसिजोदर श्रीमुषादृशा। सरसिजोदर श्रीमुषादृशा। सुरतनाथ ते अशुल्कदासिका। सुरतनाथ ते अशुल्कदासिका। वरद निघ्नतो नेह किं वधः। वरद निघ्नतो नेह किं वधः। विषजलाप्ययात् व्यालराक्षसात्। विषजलाप्ययात् व्यालराक्षसात्। वर्षमारुतात् वैद्युतानलात्। वर्षमारुतात् वैद्युतानलात्। वृषमयात्मजात् विश्वतो भयात्। वृषमयात्मजात् विश्वतो भयात्। ऋषभते वयं रक्षिता मुहुः। ऋषभते वयं रक्षिता मुहुः। न खलु गोपिका नन्दनो भवान्। न खलु गोपिका नन्दनो भवान्। अखिलदेहिनाम् अन्तरात्मधृक्। अखिलदेहिनाम् अन्तरात्मधृक्। विघनसार्थितो विश्वगुप्तये। विघनसार्थितो विश्वगुप्तये। सखौ देयिवान् सात्वतां कुले। सखौ देयिवान् सात्वतां कुले। विरचिता भयं वृष्णिधुर्यते। विरचिता भयं वृष्णिधुर्यते। चरणमीयुषां संसृतेर्भयात्। चरणमीयुषां संसृतेर्भयात्। करसरोरुहं कान्तकामदं। करसरोरुहं कान्तकामदं। शिरसि देहिनः श्रीकरग्रहम्। शिरसि देहिनः श्रीकरग्रहम्। व्रजजनार्तिहन् वीरयोषितां। व्रजजनार्तिहन् वीरयोषितां। निजजनस्मय ध्वंसनस्मित। निजजनस्मय ध्वंसनस्मित। भज सखे भवत् किङ्करी स्मनो। भज सखे भवत् किङ्करी स्मनो। जलरुहाननं चारु दर्शय। जलरुहाननं चारु दर्शय। प्रणतदेहिनां पापकर्षणं। प्रणतदेहिनां पापकर्षणं। तृणचरानुगं श्रीनिकेतनं। तृणचरानुगं श्रीनिकेतनं। फणिफणार्पितं ते पदाम्बुजं। फणिफणार्पितं ते पदाम्बुजं। कृणुकुचेषु नः कृन्धि हृच्छयम्। कृणुकुचेषु नः कृन्धि हृच्छयम्। मधुरया गिरा वल्गुवाक्यया। मधुरया गिरा वल्गुवाक्यया। बुधमनोज्ञया पुष्करेक्षण। बुधमनोज्ञया पुष्करेक्षण। विधिकरीरिमा वीरमुह्यतीः। विधिकरीरिमा वीरमुह्यतीः। अधरसीधुना प्याययस्वनः। अधरसीधुना प्याययस्वनः। तव कथामृतं तप्तजीवनं। तव कथामृतं तप्तजीवनं। कविभिरीडितं कल्मषापहं। कविभिरीडितं कल्मषापहं। श्रवणमङ्गलं श्रीमदाततं। श्रवणमङ्गलं श्रीमदाततं। भुवि गृह्णन्ति ते भूरिदा जनाः। भुवि गृह्णन्ति ते भूरिदा जनाः। प्रहसितं प्रिय प्रेमवीक्षणं। प्रहसितं प्रिय प्रेमवीक्षणं। विहरणं च ते ध्यानमङ्गलम्। विहरणं च ते ध्यानमङ्गलम्। रहसि संविदो या हृदि स्पृशः। रहसि संविदो या हृदि स्पृशः। कुहकनो मनः क्षोभयन्ति। कुहकनो मनः क्षोभयन्ति। चलसि यद्व्रजाच्चारयन् पशून्। चलसि यद्व्रजाच्चारयन् पशून्। नलिनसुन्दरं नाथ ते पदं। नलिनसुन्दरं नाथ ते पदं। शिलतृणाङ्कुरैः सीदतीति नः। शिलतृणाङ्कुरैः सीदतीति नः। कलिलतां मनः कान्त गच्छति। कलिलतां मनः कान्त गच्छति। दिनपरीक्षये नीलकुन्तलैः। दिनपरीक्षये नीलकुन्तलैः। वनरुहाननं बिभ्रदावृतं। वनरुहाननं बिभ्रदावृतं। घनरजस्वलं दर्शयन् मुहुः। घनरजस्वलं दर्शयन् मुहुः। मनसि न स्मरं वीरयच्छसि। मनसि न स्मरं वीरयच्छसि। प्रणतकामदं पद्मजार्चितं। प्रणतकामदं पद्मजार्चितं। धरणिमण्डनं ध्येयमापदि। धरणिमण्डनं ध्येयमापदि। चरणपङ्कजं शन्तमं च ते। चरणपङ्कजं शन्तमं च ते। रमणनस्तनेष्वर्पयाधिहन्। रमणनस्तनेष्वर्पयाधिहन्। सुरतवर्धनं शोकनाशनं। सुरतवर्धनं शोकनाशनं। स्वरितवेणुना सुष्ठुचुम्बितं। स्वरितवेणुना सुष्ठुचुम्बितं। इतररागवे स्मारणं नृणाम्। इतररागवे स्मारणं नृणाम्। वितरवीरनः ते धरामृतं। वितरवीरनः ते धरामृतम्। अटति यद्भवान् अह्निकाननम्। अटति यद्भवान् अह्निकाननम्। त्रुटिर्युगायते त्वामपश्यताम्। त्रुटिर्युगायते त्वामपश्यताम्। कुटिलकुन्तलं श्रीमुखं च ते। कुटिलकुन्तलं श्रीमुखं च ते। जड उदीक्षतां पक्ष्मकृदृशां। जड उदीक्षतां पक्ष्मकृदृशां। पतिसुतान्वय भ्रातृबान्धवान्। पतिसुतान्वय भ्रातृबान्धवान्। अतिविलङ्घ्यतेऽन्त्यच्युतागताः। अतिविलङ्घ्यतेऽन्त्यच्युतागताः। गतिविदस्तवोद्गीतमोहिताः। गतिविदस्तवोद्गीतमोहिताः। कितवयोषितः कस्त्यजेन्निशि। कितवयोषितः कस्त्यजेन्निशि। रहसि संविदं हृच्छयोदयम्। रहसि संविदं हृच्छयोदयम्। प्रहसिताननं प्रेमवीक्षणं। प्रहसिताननं प्रेमवीक्षणं। बृहदुरश्रियो वीक्ष्य धाम ते। बृहदुरश्रियो वीक्ष्य धाम ते। मुहुरति स्पृहा मुह्यते मनः। मुहुरति स्पृहा मुह्यते मनः। व्रजवनौकसां व्यक्तिरङ्गते। व्रजवनौकसां व्यक्तिरङ्गते। वृजिनहन्त्र्यलं विश्वमङ्गलम्। वृजिनहन्त्र्यलं विश्वमङ्गलम्। त्यज मनाक्चनः। त्वत्स्पृहात्मनाम्। त्यजमनाच्चनः त्वत्स्पृहात्मना। स्वजनहृदृजां यन्निषूदनम्। स्वजनहृदृजां यन्निषूदनम्। यत्ते सुजातचरणाम्बुरुहं स्तनेषु। यत्ते सुजातचरणाम्बुरुहं स्तनेषु। भीताः शनैः प्रियदधीमहि कर्कशेषु। भीताः शनैः प्रियदधीमहि कर्कशेषु। तेनाटवीमटसि तद्व्यथतेन किं स्वित्। तेनाटवीमटसि तद्व्यथतेन किं स्वित्। कूर्पादिभिर्भ्रमति धीर्भवदायुषां नः। कूर्पादिभिर्भ्रमति धीर्भवदायुषां नः। कूर्पादिभिर्भ्रमति धीर्भवदायुषां नः। श्रीकृष्ण गोविन्द हरे मुरारे। हे नाथ नारायण वासुदेव। श्रीकृष्ण गोविन्द हरे मुरारे। हे नाथ नारायण वासुदेव। श्रीकृष्ण गोविन्द हरे मुरारे। हे नाथ नारायण वासुदेव। हे नाथ नारायण वासुदेव। हे नाथ नारायण वासुदेव। हे नाथ नारायण वासुदेव। श्रीशुक उवाच। इति गोप्यः प्रगायन्त्यः प्रलपन्त्यश्च चित्रधा। रुरुदुः सुस्वरं राजन् कृष्णदर्शनलालसाः। तासामाविरभूच्छौरिः स्मयमानमुखाम्बुजः। पीताम्बरधरस्रग्वी साक्षान्मन्मथमन्मथः। इति श्रीमद्भागवतमहापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडायां गोपीगीतं नाम 31 अध्यायः।